रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रैं रों रा अस्य उषा समिदशिंगाञ्चैत्रेभ्यो रे नमः
ॐ ह्रां ह्रीं रूं रूं रें रां रों रा अस्य सा समदर्शनां चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रां रों रा अस्य सा समदर्शनां चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रां रों रा अस्य सा समदर्शनां चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रां रों रा अस्य सा समदर्शनां चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रां रों रा अस्य सा समदर्शनां चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रां रों रा अस्य सा समदर्शनां चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रां रों रा अस्य सा समदर्शनां चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रां रों रा अस्य सा समदर्शनां चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रां रों रा अस्य सा समदर्शनां चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रां रों रा अस्य सा समदर्शनां चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रां रों रा अस्य सा समदर्शनां चैत्रेभ्यो रे नमः ॐ ह्रां ह्रीं रूं रूं रें रां रों रा शिवसा समदर्शनां चैत्रेभ्यो रे नमः। जय बोलो ऋषि मंडल जाप की जय। चलिए चलते हैं आज गुरु ग्रह आणि शनिवारक अंतिम तीर्थंकर महावीर भगवान, कलिकुंड चिंतामणि पार्श्वनाथ भगवान, माँ सरस्वती, माँ पद्मावती और महालक्ष्मी। जय बोलो महावीर भगवान की जय, कलिकुंड चिंतामणि पार्श्वनाथ भगवान की जय, परम पूज्य संताचे श्री गुंधर नंदी गुरुदेव की जय। मंगलाष्टक प्रारंभ करते हैं। श्रीमन्नम्रसुरासुरेन्द्रमुकुट प्रद्योतरत्नप्रभा भासत्पादनकेन्दवप्रवचना बोधिन्दवस्थायिना ये सर्वे जिनसिद्धसूर्यनुभूतास् ते पाठका साधवा स्तुत्या योगिजनैश्च पञ्चगुरुवा कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम्। सम्यग्दर्शनबोधवृत्तममलम् रत्नत्रयं पावनम् मुक्तिश्रीनगराधिनाथजिनपत् युक्तोपवर्गप्रदा धर्मसुक्तिसुधा च चैत्यमखिलम् चैत्यालयं श्रालयम् प्रोक्तं च त्रिविधं चतुर्विधममी कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम्। कैलासे वृषभस्य निवृत्तिमही वीरस्य पावापुरे चम्पायां वसुपूज्य सज्जिनपते सम्मेदशैलेर्हता शेषाणामपि चोर्जयन्त शिखरे नेमीश्वरस्यार्हतो निर्वाणावनय प्रसिद्धविभवा कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम्। ज्योतिर्व्यन्तर्भावनामरगृहे मेरौ कुलाद्रौ तथा
जम्बूशाल्मलिचैत्यशाखिषु तथा वक्षाररूप्यादृशु इक्ष्वाकारगिरौ च कुण्डलनगे द्वीपे च नन्दीश्वरे शैले ये मनुजोत्तरे जिनगृहा कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम्। यो गर्भावतरोत्सवो भगवता जन्माभिषेकोत्सवो यो जातः परिनिष्क्रमेण विभवो यज्ञेवलज्ञानभाक् यज्ञैवल्यपुरप्रवेशमहिमा सम्भावितस्वर्गिभिः कल्याणानि च तानि पञ्च सततम् कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम्। इत्थं श्रीजिनमङ्गलाष्टकमिदम् सौभाग्यसम्पत्प्रदम् कल्याणेषु महोत्सवेषु सुधियस् तीर्थङ्कराणामुषा ये शृण्वन्ति पठन्ति तैश्च सुजनैः धर्मार्थकामान्विता लक्ष्मीराश्रयते व्यपायरहिता निर्वाणलक्ष्मीरपि कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् कुर्वन्तु सन् मङ्गलम्। मङ्गलं भगवान् वीरो मङ्गलं गौतमो गणे मङ्गलं कुन्दकुन्दाद्यो जैनधर्मोऽस्तु मङ्गलम्। सर्वमङ्गलमाङ्गल्यं सर्वकल्याणकारकम् प्रधानम् सर्वधर्माणां जैनं जयतु शासनम् जैनं जयतु शासनम् जैनं जयतु शासनम्।
लग्नरत्नकिरणच्छविधूसराङ्घ्रिं प्रस्वेदतापमलमुक्तमपि प्रकृष्टैर्भक्त्याजलैर्जिनपतिं बहुधाभिषिञ्चे। ॐ ह्रीं श्रीं क्लीं ऐं अरं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झ्रीं झ्रीं श्रीं श्रीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय ॐ नमो अर्हते भगवते श्रीमते जलाभिषेकं करोमि स्वाहा करोमि स्वाहा करोमि स्वाहा। उदक चंदन तंदुल पुष्पैश्चरु सुदीप सुधूप फलार्घ्य धवल मंगल गान रवाकुले जिन गृह जिन नाथ महं यजे। ॐ ह्रीं श्रीं क्लीं वरुरक्षेत्रस्य नवग्रह तीर्थंकरोपरि जलाभिषेकम् अर्घ्यं निर्वपामीति स्वाहा। शर्करोधैर्भक्त्या जिनस्य स्नपनं करोमि भक्त्या जिनस्य स्नपनं करोमि। ॐ ह्रीं श्रीं क्लीं ऐं अरं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झ्रीं झ्रीं श्रीं श्रीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय ॐ नमो अर्हते भगवते श्रीमते शर्कराभिषेकं करोमि स्वाहा करोमि स्वाहा करोमि स्वाहा। उदक चंदन तंदुल पुष्पैश्चरु सुदीप सुधूप फलार्घ्य धवल मंगल गान रवाकुले जिन गृह जिन नाथ महं यजे। ॐ ह्रीं श्रीं क्लीं वरुरक्षेत्रस्य नवग्रह तीर्थंकरोपरि शर्कराभिषेकम् अर्घ्यं निर्वपामीति। धारा सद्यः पुनातु जिनबिम्बगतैव युष्मान्। ॐ ह्रीं श्रीं क्लीं ऐं अरं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झ्रीं झ्रीं श्रीं श्रीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय ॐ नमो अर्हते भगवते श्रीमते इक्षुरसाभिषेकं करोमि स्वाहा करोमि स्वाहा करोमि स्वाहा। उदक चंदन तंदुल पुष्पैश्चरु सुदीप सुधूप फलार्घ्य धवल मंगल गान रवाकुले जिन गृह जिन नाथ महं यजे।